दशमस्कन्धः अतेकषष्टितमोऽध्यायः 61st चाप्टर्। श्रीशुक उवाच एकैकशस्ता कृष्णस्य पुत्रान् दशदशाबलाः अजीजनन्नवमनान् पितुः सर्वात्मसम्पदा गृहान् अनपगं वीक्ष्य राजपुत्र्योच्युतं स्थितं प्रेष्टं यमन् सतस्वं स्वं न तत्तत्त्वविदस्त्रियः चार्वब्जकोशवदनायतबाहुनेत्रसप्रेमः सरसवीक्षितवल्गुजल्पैः सम्मोहिता भगवतो न मनो विजेतुं स्वैर्विभ्रमैः समशकन् वनिता विभूम्नः स्मायावलोकलवदर्शितभावहारी भ्रूमण्डलः प्रहितसौरत मन्त्रशौण्डैः पत्न्यस्तु षोडशसहस्रमनङ्गबाणैः यस्येन्द्रियं विमथितुं करणैर्न शेकुः इत्थं रमापतिमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीया भेजुर्मुदा विरतमेदितयानुरागः सावलोकनवसङ्गमलालसाध्यम् प्रत्युद्गमासनवरार्हणपादशौचताम्बूलविश्रमणवीजनगन्धमाल्यैः केशः प्रसारशयनस्नपन उपहार्घैः दासीशता अपि विभोर्विददुस्पदास्यं तासां यादशपुत्राणां कृष्णस्त्रीणां पुरोदिताः अष्टौ महिष्यः तत्पुत्रान् प्रद्युम्नादीन् गृणामि ते चारुदेष्णः सुदेष्णश्च चारुदेहश्च वीर्यवान् सुचारुः चारुगुप्तश्च भद्रचारुस्तथा परः चारुचन्द्रो विचारुश्च चारुश्च दशमो हरेः प्रद्युम्नः प्रमुखा जाता रुक्मिण्यां नावमाः पितुः भानुः सुभानुस्वर्भानुः प्रभानुः भानुमान् तथा चन्द्रभानुः बृहद्भानुः अतिभानुस्तथाष्टमः श्रीभानुः प्रतिभानुश्च सत्यभामात्मजा दश साम्बः सुमित्रः पुरुजित् शतजिच्च सहस्रजित् विजयः चित्रकेतुश्च वसुमान् द्रविडक्रतुः जाम्बवत्या सुता ह्येते साम्बाध्या पितृसम्मताः वीरः चन्द्रोश्वसेनश्च चित्रगुल्वेगवान् वृषः आमः शङ्कुल्वसुश्रीमान् कुन्तिः नाग्नजिते सुताः श्रुतः कविर्वृषो वीरः सुबाहुर्भद्र एकलः शान्तिर्दशः पूर्णमासः कालिन्द्याः सोमको वरः प्रघोषो गात्रवान् सिंहः बलप्रबल ऊर्ध्वगः माद्र्या पुत्रा महाशक्तिः सह ओजोपराजितः वृको हर्षो नीलो गृध्रो वर्धनुन्नाद एव च महाशः पावनो वह्निः मित्रविन्दात्मजाक्षुधिः सङ्ग्रामजिद्बृहत्सेनः शूरः प्रहरणो अरिजित् जयः सुभद्रो भद्राय वाम आयुश्च सत्यकः दीप्तिमान् ताम्रतप्ताद्या रोहिण्यास्तनया हरेः प्रद्युम्ना चानिरुद्धो भूत् रुक्मवत्यां महाबलः पुत्र्यां तु रुक्मिणो राजन् नाम्ना भोजकटे पुरे
एतेषां पुत्रपौत्राश्च बभूवुः कोटिशो नृप मातरः कृष्णजातानां सहस्राणि च षोडश राज उवाच कथं रुक्मी अरिपुत्राय प्रादाद्दुहितरं युधे कृष्णेन परिभूतस्तं हन्तुं रन्ध्रं प्रतीक्षते एतदाख्याहि मे विद्वन् द्विषोर्वैवाहिकं मितः अनागतम् अतीतं च वर्तमानम् अतीन्द्रियं विप्रकृष्टं व्यवहितं सम्यक् पश्यन्ति योगिनः। श्रीशुक उवाच वृतस्वयंवरे साक्षात् अनङ्गः अङ्गयुतस्तया राज्ञः समेता निर्जित्य जहारैकरथो युधे यद्यप्यनुस्मरन् वैरं रुक्मी कृष्णावमानितः व्यतरद्भागिनेयाय सुतां कुर्वन् स्वसुप्रियं रुक्मिण्याः तनयां राजन् कृतवर्मसुतो बली उपयेमे विशालाक्षीं कन्यां चारुमतीं किल दौहित्राय अनिरुद्धाय पौत्रीं रुप्यददाधरेः रोचनां बद्धवैरोऽपि स्वसुप्रियचिकीर्षया जानन् अधर्मं तद्यौनं स्नेहपाशानुबन्धनः तस्मिन्नभ्युदये राजन् रुक्मिणी रामकेशवौ पुरं भोजकटं जग्मुः साम्बप्रद्युम्नकादयः तस्मिन्निवृत्त उद्वाहे कालिङ्गः प्रमुखा नृपाः दृप्तास्ते रुक्मिणं प्रोचुः बलम् अक्षैर्विनिर्जय अनक्षज्ञो ह्ययं राजन् अपि तद्व्यसनं महत् इत्युक्तो बलमाहूय तेनाक्षैरुक्मि अदीव्यत शतं सहस्रमयुतं रामः तत्राददे पणं तं तु रुक्मी अजयत्तत्र कालिङ्गः प्राहसद्बलं दन्तान् सन्दर्शयन् उच्चैः नामृष्यत्तद् हलायुधः ततो लक्षं रुक्म्यगृह्णाद् ग्लहं तत्राजयद्बलः जितवानहमित्याह रुक्मीकैतवमाश्रितः मन्युना क्षुभितः श्रीमान् समुद्र इव पर्वणि जात्यारुणाक्षोतिरुषा न्यर्बुदं ग्लहमाददे तं चापि जितवान् रामः धर्मेण छलमाश्रितः रुक्मीजितं मया त्रेमे वदन्तुः प्राश्निका इति तदा ब्रवीण भोवाणी बलेनैव जितो ग्लहः धर्मतो वचनेनैव रुक्मी वदति वै मृषा तामनादृत्य वैदर्भो दुष्टराजन्यचोदितः सङ्कर्षणं परिहसन् बभाषे कालचोदितः नैवाक्षको विदायूयं गोपालावनगोचराः अक्षैर्दीव्यन्ति राजानो बाणैश्च नभवादृशाः रुक्मिणैवम् अधिक्षिप्तः राजभिश्च उपहासितः क्रुद्धः परिघमुद्यम्य जघ्ने तं नृम्ण संसदि कलिङ्गराजं तरसा गृहीत्वा दशमे पदे दन्तानपातयत् क्रुद्धः यो हसद्विवृतैर्द्विजैः
अन्ये निर्भिन्नबाहुरुशिरसो रुधिरोक्षिताः राजानो दुद्रुवुर्भीता बलेन परिघार्दिताः निहते रुक्मिणीश्याले नाब्रवीत् साध्वसाधुवा रुक्मिणी बलयो राजन् स्नेहभङ्गभयादरिः ततो निरुद्धं सह सूर्ययावरं रथं समारोप्य ययुकुशस्थलीं रामादयो भोजकटादशार्हाः सिद्धा किलार्था मधुसूदनाश्रयाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धविवाहे रुक्मिवधो नाम एकषष्टितमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।